ॐ विष्णु भास्वत्किरीटङ्गदबळगळा कळपहारूधरं श्रोणी वृषासवक्षुमणिमकरमहा कुण्डलामण्डितङ्गं हस्ताभ्यो चक्रखण्डजगदमणं पीतकोशेयवासम् विद्युद्भासमुद्य दिनकरसदृशं पद्मसंस्थं नमामि। सहस्रसि पुष्पं दत्त्वा ॐ अं कं खं गं घं ऊं आं अङ्गुष्ठाभ्यां नमः। ॐ ईं चं छं जं झं यं यं च जनाभ्यां स्वाहा। ॐ ऊं टं ठं डं ढं णं ऊं मध्यमाभ्यां गौषट्। ॐ ऐं तं खं तं धं नं यनामिकाभ्यां हुं। ॐ वं बं फं बं भं वं कनिष्ठाभ्यां गौषट्। अं जं रं लं मं सं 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 हं लं प्यं अस्त्राय फट्। ॐ अं गं खं गं घं ऊं आं हृदयाय नमः। ॐ ईं चं छं जं झं यं यं शिरसे स्वाहा। ॐ ऊं टं ठं डं ढं णं ऊं कवचाय हुं। ॐ वं बं फं बं वं अस्त्राय फट्। करतलकरोष्ठाभ्यां अस्त्राय फट्। ॐ आधारे लिङ्गनाभौ हृदय सरसिजे कण्ठमूले ललाटे।